ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। गतपाठे अस्माभिः यद्यत् पठितं तदेकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अलुक्समासप्रकरणे भवामः। तत्र दशमः पाठः अलुक्समासप्रकरणस्य गतः पाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः क्रमशः एते विषयाः पठिताः। तत्र आमुष्यायणा मुष्यपुत्रिका मुष्यकुलिकेति च इत्यस्य वार्तिकस्य आमुष्यपुत्रिका आमुष्यकुलिका इति अवशिष्टम् उदाहरणद्वयम् अस्माभिः साधितम्। ततः परं देवानां प्रिय इति च मूर्खे इति वार्तिकेन मूर्खार्थे देवानां प्रिय इति शब्दे षष्ठ्यन्तस्य पदस्य षष्ठ्याः अलुकु तत्र निपातितः। ततः परं शेपपुच्छलाङ्गुलेषु शुनः इति वार्तिकान्तरं पठितं। तत्र शुनश्शेपः, शुनः पुच्छः, शुनो लाङ्गूलः इत्यादीनि उदाहरणानि दृष्टानि। ततः दिवसश्च दासे इति वार्तिकं पठितं। तस्य दिवोदासः इति उदाहरणं दृष्टं। ततः पुत्रेण्यतरस्याम् इति सूत्रं पठितं। तस्य सूत्रस्य दास्याः पुत्रः इति षष्ठ्याः अलुग्युक्तम् उदाहरणं पक्षे लुगपि भवति इति कृत्वा दासीपुत्रः इति उदाहरणं दृष्टं। प्रत्युदाहरणं तु तत्र ब्राह्मणीपुत्रः इति दृष्टं। ततः अस्माभिः सूत्रम् आरब्धं तत्र ऋतो विद्यायोनिसम्बन्धेभ्यः इति। ऋतो विद्यायोनिसम्बन्धेभ्यः इत्यस्य सूत्रस्य पदविभागः, सूत्रार्थः, किञ्च तत्र एकम् उदाहरणम् अपि अस्माभिः दृष्टं। होतुरन्ते वासी। होतुरन्ते वासी इत्यत्र षष्ठ्याः अलुक् भवति। समग्रम् एकमेव पदमिदं होतुरन्ते वासी इति भवति। अस्य च सूत्रस्य अर्थं वयं जानीम एव यत् विद्यासम्बन्धयोनिसम्बन्धवाचिनः ऋदन्तात् षष्ठ्याः अलुक् भवति इति तत्र एकम् उदाहरणम् अस्य अस्माभिः दृष्टं। तत्र होतुरन्ते वासी इत्यत्र होतृशब्दस्य तत्र विद्यासम्बन्धप्रवृत्तिनिमित्तकत्वं कथं भवति इत्यपि अस्माभिः गते पाठे विचारितम्। अस्य एव सूत्रस्य अग्रिमम् उदाहरणम् इदानीम् अस्माभिः वर्तते साधनीयम्। तत्र व्याख्याता अग्रे किं कथयन्नस्ति इति पश्यन्तः अग्रिमम् अवशिष्टं विचारं सूत्रस्यास्य वयं करिष्यामः। तत्र इदानीम् अस्माकम् अलुक्समासप्रकरणस्य 11 पाठः एष आरब्धः भवति। तत्र होतुः पुत्र इति कथयति, अर्थात् तदुदाहरणं गत्वा पश्यन्तु इति। मूले होतुः पुत्रः इति उदाहरणं खलु दत्तम्। आम्, तत्र कथयति व्याख्याता विद्यासम्बन्धवाचिनः उदाहरणान्तरमिदं, नाम अन्यदिदम् उदाहरणम् एकं भवति। तत्र विद्यासम्बन्धवाचिनः एकमुदाहरणम् अस्माभिः दृष्टं।
होतुरन्ते वासी यत्र ऋतोविद्यायोनिसम्बन्धेभ्यः इत्यनेन सूत्रेण ऋकारान्तात् विहिता या षष्ठी तस्याः षष्ठ्याः अलुक् कृतः। तर्हि होतुः पुत्रः इति अन्यदुदाहरणम्। होतुः पुत्रः इत्युदाहरणे अपि होतुः अस्माभिः तत्र यथा होतुरन्ते वासी इत्युदाहरणे विद्यासम्बन्धवृत्तिनिमित्तकत्वं ज्ञातं तद्वत् होतुः पुत्रः इत्युदाहरणे अपि होतृशब्दस्य विद्यासम्बन्ध प्रवृत्तिनिमित्तकत्वम् अस्माभिः भवति ज्ञेयम्। तत्र होतुः पुत्रः इत्येव विग्रहः लौकिकविग्रहः। अलौकिकविग्रहस्तु तावत् होतृ ङस् पुत्र सु षष्ठी समासः, षष्ठी इत्यनेन समासः, प्रातिपदिकसंज्ञा सुब्लुकः प्राप्तिः, परन्तु ऋतोविद्यायोनिसम्बन्धेभ्यः इत्यनेन सूत्रेण तत्र षष्ठ्याः अलुक् भवति। अतः अलुकि सति होतृशब्दस्य षष्ठीविभक्तेः एकवचने ङस् प्रत्ययः तथैव तिष्ठति, स्वादिकार्यं विधाय होतुः इति सिद्ध्यति। तत्र समस्तपदे अपि होतुः पुत्रः इत्येव तत्र प्रयोगः भवति। होतुः पुत्रः इति विसर्गः अपि तत्र अर्हति भवितुं पक्षे तत्र उपद्मानीयत्वस्यापि वयं पाठम् उच्चारणं वा लेखनं वा कर्तुं शक्नुमः। होतुः पुत्रः इत्यपि वक्तुं शक्नुमः एव। तत्र अग्रे कथयति व्याख्याता, नाम एतावत्पर्यन्तम् अस्माभिः विद्यासम्बन्धवाचिनः षष्ठ्याः अलुकः उदाहरणद्वयं दृष्टम्। अग्रे कथयति अथ योनिसम्बन्धवाचिनम् उदाहरति इति। योनिसम्बन्धवाचिनस्य वाचिनः उदाहरणम् अत्र यच्छन् वर्तते। पितुरन्ते वासी पितुः पुत्रः, अस्यापि उदाहरणद्वयम् अत्र प्रदत्तवान् ग्रन्थकारः। तर्हि तत्र पितुरन्ते वासी इत्यत्र कथयति पितुः शिष्यः, नाम अन्तेवासी कः भवति, अन्तेवासी शिष्यः भवति इति। तर्हि तत्र नाम अयं यः अन्तेवासी वर्तते, यः शिष्यः वर्तते, सः तस्य पुत्रः एव वर्तते, कश्चन अन्यः नास्ति, एवं किल। अतः अत्र उभयोः जन्यजनकभावः कश्चन वर्तते, जन्यजनकसम्बन्धः कश्चन वर्तते। कस्य? पितुः तस्य च पुत्ररूपस्य शिष्यस्य, एवं किल। अतः अत्र योनिसम्बन्धः गम्यमानः वर्तते। तत्र योनिशब्देन किं ग्राह्यं नाम जननसम्बन्धवाचकत्वम् अत्र ग्राह्यं। जन्यजनकभावः अत्र, जन्यजनकसम्बन्धः अत्र योनिशब्देन ग्राह्यः, एवं किल। अथवा योनिः नाम उत्पत्तिः इत्यपि कथयामः। नाम तत्र उत्पाद्योत्पादकभावः अथवा उत्पादकोत्पाद्यभावः वा अत्र ग्राह्यः भवति। अतः वस्तुतः सः शिष्यः अस्ति, अन्तेवासी नाम शिष्यः अस्ति चेत् सः तस्मात् काञ्चन विद्यामपि पठन् अस्ति, स्वस्य पुत्रादेव।
अतः वस्तुतः पश्यामः यदि अन्तेवासी इति उदाहरणे पितुरन्तेवासी इत्यस्मिन् उदाहरणे अन्तेवासी इति शब्देन शिष्यार्थः गम्यते। पिता अस्ति इत्यनेन तत्र योनिसम्बन्धार्थः गम्यते। अतः अत्र उभयम् अपि अस्ति इति अस्माभिः वक्तुं शक्यते। नाम पितृन्तेवासी इत्यत्र विद्यासम्बन्धवाचकत्वमपि वर्तते, अपि च योनिसम्बन्धवाचकत्वमपि वर्तते इति। अन्तेवासी इति शब्दग्रहणेन शिष्यः नाम कः भवति? यः अस्माकं सकाशात् विद्यायाः ग्रहणं करोति सः अस्माकं शिष्यः भवति। एवं खलु गुरुकुलपद्धतौ एषः सिद्धान्तः। एवं तर्हि पिता एव यदि गुरुः, तर्हि तत्र विद्यासम्बन्धप्रसङ्गः अपि गम्यमानः वर्तते। अपि च यदि तत्र नाम पिता जनकः खलु, अतः जन्यजनकभावसम्बन्धं पुरस्कृत्य तत्र योनिसम्बन्धवाचकत्वमपि गम्यमानं वर्तते अस्य उदाहरणस्य। अतः उभयमपि अत्र सङ्गच्छते इति भाति। एवमेव गते उदाहरणे पश्यन्तु, होतुः पुत्रः इति। होतुः पुत्रः इति होतृशब्दस्य विद्या सम्बन्धवृत्तिनिमित्तकत्वं वर्तते। तस्य पुत्रः अस्ति इति कृत्वा होता तस्य पिता अपि वर्तते। अतः योनिसम्बन्धवाचकत्वमपि तत्र गम्यमानं वर्तते। होतुरन्तेवासी तु तत्र तु तथा नास्ति। तत्र तु केवलः विद्यासम्बन्धवाचकत्वमेव गम्यमानं वर्तते इति समन्वयनं कर्तव्यम्। होतुरन्तेवासी पितुरन्तेवासी इत्यत्र रूपसिद्धौ नास्ति क्लेशः। यथा होतुरन्तेवासी इति रूपं साधितं तद्वत् साक्षात् पितुरन्तेवासी इत्यपि प्रयोगः सिद्ध्यति। षष्ठ्याः अलुग्युक्तः प्रयोगः। एवञ्च अग्रे अन्यत् नाम शुद्धं केवलं योनिसम्बन्धस्य एव उदाहरणं यद्वर्तते तद् प्रस्तौति अग्रे। पितुः पुत्रः इति। अत्र किमपि नास्ति। यथा अस्माभिः होतुः पुत्रः इति साधितं तद्वत् पितुः पुत्रः योनिसम्बन्धवाचकत्वम् अत्र गम्यते इत्यर्थः। समीचीनम्। प्राक्तनमुदाहरणद्वयं साधितं यदि एतदुदाहरणद्वयस्य साधने नास्ति एव क्लेशः। साक्षात् समासादिकं सर्वं तद्वदेव वर्तते, शब्दानां परिवर्तनं वर्तते तावदेव इति एतावान् विशेषः एषु उदाहरणेषु वर्तते। इदानीं वयम् अत्र विद्यमानं किञ्चन वार्तिकं पठामः। वार्तिकं भवति एवम्। विद्यायोनिसम्बन्धेभ्यस्तत्पूर्वोत्तरग्रहणं पुनः पठामि। विद्यायोनिसम्बन्धेभ्यस्तत्पूर्वोत्तरपदग्रहणम् इत्यस्ति। एवं किल? वार्तिकस्य पदच्छेदं पश्यन्तु। विद्यायोनिसम्बन्धेभ्यः इति। तत्र पञ्चमी विभक्तिः भवति। तत्पूर्वोत्तरपदग्रहणम् इति। पूर्वञ्च एतद् उत्तरञ्च पूर्वोत्तरे पूर्वोत्तरे च इमे पदे च पूर्वोत्तरपदे पूर्वोत्तरपदयोः ग्रहणं पूर्वोत्तरपदग्रहणं तेषां पूर्वोत्तरपदग्रहणं तत्पूर्वोत्तरपदग्रहणं तेषां केषां विद्यायोनिसम्बन्धवाचकानाम् इति। इतोपि अर्थः तत्र स्फुटीभविष्यति यदा वयम् उदाहरणानि द्रक्ष्यामः। व्याख्याता किं कथयति तत् पश्यन्तु। ननु होतृधनं पितृधनम् इत्यत्रापि अलुक् स्यात् न वा? होतृधनम् इत्यत्र होतृशब्दः विद्यासम्बन्धवाचकः, पितृधनम् इत्यत्र पितृशब्दः तत्र योनिसम्बन्धवाचकः। अतः प्रकृते अपि
नाम अलुक् स्यात्, षष्ठ्याः अलुक् स्यात्, परन्तु अत्र अलुक् नापेक्षितः, अत्र लुगेव अपेक्षितः। अतः होतृधनं पितृधनम् इत्येव तत्र साधनीयं वर्तते। अतः होतृधनं पितृधनम् इत्यत्रापि षष्ठ्याः अलुग् यथा न स्यात्, तदर्थं तत्र उच्यते। किमुच्यते नाम इत्यत्रापि अलुक् स्यात् इत्यतः आह किमुच्यते, वार्तिकमुच्यते इत्यर्थः। तच्च अस्माभिः पठितम् अधुना, तस्य पदविभागः दृष्टः एव। तत् कथयन् अस्ति, विद्यायोनिसम्बन्धेभ्यस्तत्पूर्वोत्तरपदग्रहणम् इति कथयति। विद्यायोनिसम्बन्धेभ्यः इत्यत्र नाम सूत्रे विद्यायोनिसम्बन्धेभ्यः, ऋतो विद्यायोनिसम्बन्धेभ्यः इति सूत्रे इत्यत्र विद्यासम्बन्धयोनिसम्बन्धवाचिनोः पूर्वोत्तरपदग्रहणम् इत्यर्थः। नाम अत्र विद्यासम्बन्धवाचीयः शब्दः वर्तते, योनिसम्बन्धवाची च यः शब्दः वर्तते, तयोः पूर्वोत्तरपदग्रहणं कर्तव्यम् इत्यर्थः। नाम पूर्वपदम् अपि च उत्तरपदं यद् वर्तते तद् उभयमपि, द्वयमपि विद्यासम्बन्धवाची भवेत्। नाम तयोः कश्चन विद्यासम्बन्धवाची भवेत् अथवा योनिसम्बन्धवाची भवेत्। तदैव तत्र पूर्वपदस्य ऋकारान्तस्य षष्ठ्याः अलुक् भवति। नाम एतादृशः तत्र पूर्वोत्तरसम्बन्धः भवेत् इति। एवं किल। तर्हि यानि उदाहरणानि दृष्टानि अस्माभिः तानि एतावता एतादृशानि एव सन्ति किल। पश्यन्तु, होतुरन्ते वासी, होतुः विद्यासम्बन्धवाचकः वर्तते। पश्यन्तु, वाचकत्वं तस्य वर्तते। अन्तेवासी यः वर्तते सोऽपि विद्यासम्बन्धवाचकः एव वर्तते। होतुः पुत्रः इत्यत्र पश्यन्तु, होतुः इति विद्यासम्बन्धवाचकः वर्तते, पुत्रः इति योनिसम्बन्धवाचकः वर्तते। अग्रिमम् उदाहरणं पश्यन्तु, पितुरन्तेवासी, पिता इति योनिसम्बन्धवाचकः वर्तते, अन्तेवासी इति विद्यासम्बन्धवाचकत्वं भजते। पितुः पुत्रः, पिता इत्यत्र योनिसम्बन्धवाचकः वर्तते, पुत्रः इत्यपि योनिसम्बन्धवाचकः एव वर्तते। अर्थात् अस्माभिः एतावता यानि उदाहरणानि दृष्टानि तानि सर्वाणि अपि उदाहरणानि, तेषु सर्वेषु अपि उदाहरणेषु पूर्वोत्तरपदे ये स्तः ते निश्चयेन विद्या, नाम पूर्वपदमपि तत्र विद्यासम्बन्धवाचकम् अस्ति अथवा योनिसम्बन्धवाचकं वर्तते, उत्तरपदमपि तत्र विद्यासम्बन्धवाचकं वर्तते अथवा योनिसम्बन्धवाचकं वर्तते इति सर्वेषु उदाहरणेषु अस्माभिः दृष्टं। समीचीनं। नाम वक्तुं किमिच्छति, नाम तत्र एकं पदं विद्यासम्बन्धवाचकम् अथवा योनिसम्बन्धवाचकम् अस्ति यदि पूर्वपदम्, उत्तरपदं विद्यासम्बन्धवाचकमपि नास्ति, योनिसम्बन्धवाचकम् अपि यदि नास्ति, तर्हि तत्र षष्ठ्याः अलुक् न। यतः उदाहरणं दत्तवान्, होतृधनं पितृधनं। होतृधनम् इत्यत्र होतृशब्दः यः वर्तते सः विद्यासम्बन्धवाचकः अस्ति, सत्यं, परन्तु धन इति शब्दः उत्तरपदत्वेन यद् विद्यमानः वर्तते अत्र, सः विद्यासम्बन्धवाचकोऽपि नास्ति, योनिसम्बन्धवाचकोऽपि नास्ति। अतः अत्र षष्ठ्याः अलुक् न भवति। एवं पितृधनम् इत्यत्रापि पितृशब्दः योनिसम्बन्धवाचकः वर्तते, परन्तु धनशब्दः योनिसम्बन्धवाचकोऽपि नास्ति, किञ्च विद्यासम्बन्धवाचकोऽपि नास्ति। अतः तत्र षष्ठ्याः अलुक् न भवति इति वार्तिकस्य अभिप्रायः। नियमः क्रियते तेन वार्तिकेन कश्चन। एवं किल। अग्रे कथयति, पश्यन्तु, वार्तिकस्य अर्थम् उक्त्वा अग्रे कथयन् अस्ति, व्याख्यानं पश्यन्तु। पूर्वोत्तरपदयोः उभयोरपि, पूर्वपदं यद् वर्तते उत्तरपदं च यद् वर्तते तस्य उभयस्यापि विद्यासम्बन्धयोनिसम्बन्ध अन्यतरवाचित्वं विवक्षितम् इति भावः। एवं खलु। नाम विद्यासम्बन्धः यः वर्तते, योनिसम्बन्धः यः वर्तते, तयोः अन्यतरवाचकत्वं तस्य भवेत्। नाम तयोः कश्चन वा एकः
अवश्यं तत्र विद्यासम्बन्धवाचकत्वं वा योनिसम्बन्धवाचकत्वं वा उभयोः पदयोः अपेक्षितम् एव इति तदेव विवक्षितम् इति भावः कथयति। होतृधनं पितृधनम् इत्यत्र उत्तरपदस्य नाम उत्तरपदं किमस्ति उदाहरणद्वये अपि धनम् इति विद्यासम्बन्धयोनिसम्बन्ध अन्यतरवाचित्वाभावात् इति नाम विद्यासम्बन्धवाचकत्वमपि तस्य नास्ति योनिसम्बन्धवाचकत्वमपि तस्य नास्ति अभावात् न षष्ठ्याः अलुगिति भावः अतः षष्ठ्याः अलुग् न भवति किन्तु लुगेव भवति अतः होतुः धनं होतृधनं पितुः धनं पितृधनम् इत्येव न तु होतुर्धनम् अथवा पितुर्धनम् इति तत्र षष्ठ्याः अलुकं कृत्वा समासः विधेयः इति कथयति। अन्यतरसम्बन्धवाचित्वस्य विवक्षितत्वादेव होतुः पुत्रः इत्यादि सिद्धम् एवं किल। होतुः इति विद्यासम्बन्धवाचकशब्दः पुत्रः इति तु योनिसम्बन्धवाचकशब्दः अतः एते प्रयोगाः ये पठिताः उपरि अस्माभिः ते प्रयोगाः सिद्धाः इति अर्थः। समीचीनम्। एतावान् विषयः अस्मिन् वार्तिके वर्तते। मन्ये भवतामत्र बोधः जातः स्यात् न जातः स्यात् यदि तर्हि पुनः पुनः तत्र चिन्तनं कर्तव्यं। किञ्च विद्यायोनिसम्बन्धवाचकानां शब्दानाम् अस्माभिः प्राक्तनेषु प्रकरणेषु अपि तत्र चिन्तनं कृतम् अस्ति। अतः नायं विषयः नूतनः भवतां कृते परन्तु विद्या नाम अलुग्विधानं वार्तिकम् इति एतद्विषयद्वयं तु अत्र अस्माभिः ऐदं प्राथम्येन पठितं भवतु। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं भवति विभाषा स्वसृपत्योः इति। सूत्रे विभाषा इति एकं पदं भवति। स्वसृपत्योः इति सप्तमीविभक्तेः द्विवचनान्तं भवति। तत्र स्वसा च स्वसृपत्योः इत्युक्तं खलु। स्वसा च पतिश्च स्वसृपती तयोः स्वसृपत्योः इति इतरेतरयोगद्वन्द्वः भवति। ऋतो विद्यायोनिसम्बन्धेभ्यः इति अनुवर्तते। षष्ठ्या आक्रोशे इत्यस्मात् षष्ठ्याः इत्यनुवर्तते। अलुगुत्तरपदे इति तु अस्ति एव भवतु। कस्सूत्रार्थः किं कथित व्याख्याता पश्यामः। रुदन्तादिति अर्थात् मूले सूत्रार्थः द्रष्टव्यः। मूले किमुक्तं रुदन्तात् षष्ठ्याः अलुग्वा स्यात् अलुग्वा स्वसृपत्योः परयोः। इदानीं रुदन्तशब्दः यः वर्तते ततः षष्ठ्याः अलुक् विकल्पेन भवति। एतावता तु विकल्पः नासीत् केन ऋतोविद्यायोनिसम्बन्धेभ्यः इत्यनेन नित्यमेव अलुग् विहितः एवं किल। तर्हि नाम अत्र तु इदानीं ऋदन्तं पूर्वपदं ऋदन्तमेव भवति नाम ऋकारान्तमेव भवति तस्य विकल्पेन अलुकु एवं किल। कदा परन्तु परतः कौ शब्दौ भवेतां नाम क्रमशः अथवा स्वसृशब्दः इति भवेत् अथवा पतिः इति शब्दः वा भवेत्। समीचीनम्। एवं तर्हि प्रयोगः साधनीयः वर्तते अस्माभिः। अग्रिमसूत्रस्य उदाहरणत्वेन तत्र प्रयोगः दत्तः वर्तते। मातुश्वसा मातुस्वसा पितुष्वसा एवं किल। पितुस्वसा एवं किल। तर्हि तत्र उदाहरणस्य आरम्भं कुर्मः। तस्मिन् उदाहरणे यत्र अग्रिमसूत्रस्य अपेक्षा भविष्यति तत्सूत्रं तत्रैव वयम् आरभामहे। समीचीनं। किमस्ति मातुश्वसा इति अस्ति। अस्तु तत्र विग्रहः कथं कर्तव्यः इति चेत् मातुः स्वसा इत्येव विग्रहः कर्तव्यः। समीचीनं। तत्र
मातृ ङस् स्वसृसु इति विग्रहः भवति। षष्ठी इत्यनेन षष्ठी तत्पुरुषः तत्र प्रातिपदिकसंज्ञा सुब्लुकः प्राप्तिः। सुब्लुक् प्राप्तः, परन्तु तत्र विभाषा सुसृपत्योः इत्यनेन सूत्रेण वयं पश्यन्तः स्मः। पूर्वपदं ऋदन्तं वर्तते, पूर्वपदस्य तत्र शब्दः ऋकारान्तः वर्तते मातृ इति। उत्तरपदत्वेन तत्र परतः स्वसृ इति शब्दः वर्तते एव। स्वसा इति प्रथमाविभक्तेः एकवचने भवति, एवं किल। अतः विकल्पेन अत्र ऋदन्तात् षष्ठ्याः अलुकु इति समीचीनम्। अतः तत्र समासे यतः मातृशब्दस्य मातुः इति रूपम् अस्माभिः शब्दाधिकारे पठितं, तद्वत् अत्रापि समासे मातुः एवं रीत्यैव श्रवणं भविष्यति, एवं किल। तर्हि मातुः स्वसृ इत्यवस्थायां, नाम समासः जातः अस्ति मातुः स्वसृ इत्यवस्थायाम्, इदानीम् अत्र स्वसृ इत्यत्र सकारस्य षत्वं कर्तव्यं वर्तते। षकारयुक्तः प्रयोगः अभीष्टः वर्तते इति कृत्वा षत्वं कर्तव्यं वर्तते। अपि च एतद् अवधानं कुर्वन्तु, सद्यः वयम् अलुक् पक्षीयानि रूपाणि एव साधयन्तः स्मः। लुक्पक्षे तु रूपाणि अस्माभिः अग्रे साधयिष्यन्ते, एवं किल। तर्हि तत्र मातुः स्वसृ इत्यवस्थायां वयं स्मः। तत्र षत्वविधायकं सूत्रम् आरभ्यते। सूत्रम् एवं भवति, मातुः पितुर्भ्यामन्यतरस्याम् इति। तत्र अष्टमाध्यायस्य तृतीयपादस्य 85तमं सूत्रमिदं भवति। षत्वप्रकरणस्थम् इदं सूत्रं भवति, एवं किल। व्याख्याता किं कथयन्नस्ति तदपि द्रष्टव्यं किल। ऋदन्तादिति विद्यासम्बन्धयोनिसम्बन्धान्यतरवाचिन इति शेषः, नाम तेषाम् तस्य अनुवर्तनं भवति इति उक्तं, तावदेव, नास्ति अत्र विशेषः, तदस्माभिः उक्तमेव। ततश्च भोक्तृस्वसा इत्यत्र नातिव्याप्तिः इति। सत्यं, नाम विद्यासम्बन्धयोनिसम्बन्धवाचिनः इति अनुवर्तते। नाम अत्रापि अन्यतरपद, नाम उभयोः पदयोः तत्र विद्यासम्बन्धयोनिसम्बन्धान्यतरवाचित्वं स्यात्। नाम अत्र पदद्वयमपि वाची, नाम पदद्वये अपि तत्र एकं पदं, नाम पूर्वपदं विद्यासम्बन्धवाचकम् अथवा योनिसम्बन्धवाचकम्, एवमेव उत्तरपदम् अपि विद्यासम्बन्धवाचकम् अथवा योनिसम्बन्धवाचकं भवेदेव इति। अतः भोक्तृस्वसा इत्यत्र नातिव्याप्तिः, नाम भोक्तृस्वसा इत्यत्र इदं लक्षणं न प्रवर्तते, नाम इदम् अलुक् न प्रवर्तते। कुतः? यतः भोक्तृस्वसा इत्यत्र भोक्तृशब्दः यः वर्तते सः न तु विद्यासम्बन्धवाचकः वर्तते, न च योनिसम्बन्धवाचकः वर्तते। अतः तत्र षष्ठ्यः अलुक् प्रसङ्गः एव नास्ति। अग्रे कथयति, पूर्वेण नित्ये प्राप्ते विकल्पोऽयं। प्राक्तनेन सूत्रेण नित्यतया प्राप्यमाणम् आसीत्, परन्तु एतेन विकल्पो विहितः। अलुक् पक्षे विशेषमाह, नाम यत्र अलुक् विधीयते तत्र विशेषः अस्ति उच्यमानः इति। किं तदेव सूत्रं यदस्माभिः आरब्धं वर्तते। कस्यां स्थितौ वयं स्मः? मातुः स्वसृ इत्यस्यां स्थितौ स्मः। तत्र उच्यते मातुः पितुर्भ्यामन्यतरस्याम् इति। सूत्रस्य पदच्छेदः द्रष्टव्यः। तत्र मातुः पितुर्भ्याम् इत्यत्र पञ्चमी विभक्तेः द्विवचनं भवति। अन्यतरस्याम् इति किञ्चन अव्ययं
विभक्तिप्रतिरूपकम् अव्ययं विकल्पबोधकं। तत्र मातापितृभ्याम् इति खलु वक्तव्यं, मातुः पितृभ्याम् इति कथमुच्यते इति चेत् मातुः इति षष्ठ्यन्तं यत्पदं, पितुः इति च षष्ठ्यन्तं यत्पदं, तयोः निष्पन्नयोः पदयोः कृतस्वादिकार्ययोः अनुकरणं विधाय प्रकृते पदत्वेन व्यवहारः क्रियमाणः वर्तते। क्वचिद् वयं प्रकृतेः अनुकरणं कुर्मः, क्वचिद् वयं समग्रस्य निष्पन्नस्य पदस्यापि अनुकरणं कुर्मः। अत्र निष्पन्नस्य पदस्य अनुकरणं कृत्वा निर्देशः कृतः वर्तते स्पष्टतार्थम्। अत्र ऋषिः स्वतन्त्रः। मातुः पितृभ्याम् इति नाम मातुः तत्र षष्ठ्यन्तं वर्तते, पितुः इति षष्ठ्यन्तं वर्तते। षष्ठ्यन्ते विद्यमानं यत् पदं मातुः, षष्ठ्यन्ते च विद्यमानं यत् पदं पितुः, तस्मात् इत्यर्थः। नाम षष्ठ्यन्तं यद् पदं मातुः, षष्ठ्यन्तं यत् पदं पितुः, नाम यस्मात् षष्ठ्याः अलुक् जातः वर्तते, षष्ठी न लुप्ता वर्तते इत्यर्थः। तस्मात् तादृशात् मातुः इति शब्दात्, तादृशात् पितुः इति शब्दात् इति वक्तुं तत्र निष्पन्नाभ्यां मातुः पितुः इति षष्ठ्यन्ताभ्यां तत्र पञ्चम्याः द्विवचनं तत्र प्रयुक्तं, तयोः निष्पन्नयोः एव तत्र अनुकरणं विधाय। प्रकृतिपदानुकरणं भवति इति दृष्टमेव, परन्तु अत्र तु प्रकृतिप्रत्ययसहितं यद् निष्पन्नं पदं वर्तते तद्वदपि अनुकरणं भवति इति सूत्रकारः ज्ञापयन् अस्ति। समीचीनम्। अस्तु, सूत्रार्थः कर्तव्यः वर्तते, तदर्थम् अपेक्षिताः अंशाः ज्ञातव्याः। किं कथयति अग्रे? मातृपितृभ्यां स्वसा इति पूर्वसूत्रात्, यच्च अस्माभिः अस्मिन् प्रकरणे अन्तिमं सूत्रं पठिष्यते अचिरेण एव। तर्हि मातृपितृभ्यां स्वसा इति पूर्वसूत्रात् स्वसा इत्यनुवर्तते, तच्च प्रथमान्तं। तत्र षष्ठ्यर्थे प्रथमा वर्तते, तद् केन? व्यत्ययेन। व्यत्ययव्यवस्था अस्माभिः तत्र पूर्वं चर्चिता वर्तते। व्यत्ययो बहुलम् इत्यस्मिन् सूत्रे विस्तरेण चर्चयिष्यते इति उक्तमेव। एवं किल? एवं तर्हि षष्ठ्यर्थे प्रथमा विभक्तिः भवति। नाम स्वसृशब्दस्य इति अर्थः लभ्यते इत्यर्थः। भवतु अग्रे किं कथयति? सहे साडस्सः भवतां पुरतः अष्टाध्यायी भवेत् अस्मिन् समये, यत्र इदं सूत्रं पठितम् अष्टमाध्याये, ततः इतोपि स्पष्टता भवति। अस्तु, सहे साडस्सः इति सूत्रात् सः इति षष्ठ्यन्तं पदम् अनुवर्तते। षष्ठ्यन्तस्य अनुवर्तनं भवति। अपदान्तस्य मूर्धन्यः इति अधिकारः वर्तते। तदाह आभ्याम् इति अर्थात् सूत्रार्थं कथयति इति। आभ्यां कथयति मातुः पितुः इति षष्ठ्यन्ताभ्याम् इत्यर्थः। मूले उक्तं खलु आभ्याम्। आभ्यां नाम काभ्यां? मातुः पितुः इति षष्ठ्यन्ताभ्याम् इति कथयन्नस्ति व्याख्याता स्पष्टीकुर्वन्। समास इति उपरि उक्तं किमुक्तं? समास इति क्व उक्तं सूत्रार्थे तत् पश्यन्तु। आभ्यां स्वसुः सस्य नाम स्वसृशब्दः यः वर्तते, तत्र यः सकारः वर्तते, आद्यः सकारः, तस्य सकारस्य षकारः भवति। स्वसृशब्दे सकारद्वयं वर्तते, परन्तु तत्र प्रथमस्य एव सकारस्य षत्वम् एतेन भवति। कथं भवति तत्सर्वं पठित्वा ज्ञास्यते। स्वसु सस्य शः नाम शः इति अर्थः कुतः? सस्य इति अर्थः कुतः आगतः? सहे साडस्सः इत्यतः सः इति षष्ठ्यन्तस्य अनुवर्तनात्। एवं किल? शः इति अर्थः कुतः आगतः इति चेत् अपदान्तस्य मूर्धन्यः इति पदात्। यतः शः मूर्धन्यः भवति, यतः शः इति लब्धः अर्थे। वा विकल्पः अर्थः कुतः आगतः? विभाषा नैव विकल्पः कुतः आगतः आसीत्? मातृपितृभ्यां स्वसा इति पूर्वसूत्रात् स्वसा इत्यनुवर्तते। षष्ठ्यर्थे प्रथमा सहे साडस्सः
इति सूत्रात् षष्ठ्यन्तं पदम् अनुवर्तते। अपदान्तस्य मूर्धन्यः इत्यधिकृतं। मातुः पितरिति षष्ठ्यन्ताभ्यामिति समास इति। अत्र विकल्पः कुतः अनुवृत्तः? षत्वप्रकरण अरे सूत्रे एव अस्ति। अहं भ्रान्तः, क्षन्तव्यः। सूत्रे एव अस्ति खलु अन्यतरस्यां। विकल्पेन भवति कदा? समासे। सस्य शो वा स्यात् समासे, नाम समासे गम्यमाने। समासे इति कुतः अनुवृत्तं तद् द्रष्टव्यं। तद्विषये व्याख्याता कथयन् अस्ति। किं कथयति पश्यन्तु। समासेऽङ्गुले सङ्गः इति सूत्रमितः पूर्वं पठितं। तस्मात् समासे इत्यनुवर्तते। समीचीनं। तर्हि षत्वं कर्तव्यं। का स्थितिः आसीत् अस्माकं? मातुः स्वसृ षत्वं विधेयम् एतेन विकल्पेन। मातुश्वसृ विभक्तिकार्यं कृत्वा, यथा मातृ इत्यस्य माता भवति, पितृ इत्यस्य पिता भवति, एवं मातुश्वसृ इत्यस्य मातुश्वसा इति भवति इत्यर्थः। समीचीनम्। एवमेव साक्षात् तत्र पितुश्वसा इति वक्तव्यं। नाम मातुः भगिनी या भवति सा मातुश्वसा इत्युच्यते। पितुः या भगिनी भवति सा पितुश्वसा इत्युच्यते। एवं किल? तर्हि तदेव कथयति। अलुकि सति षत्वे रूपम्। अग्रे कथयति मातुः स्वसा पितुः स्वसा इति अलुकि षत्वाभावे रूपम्। तत्तु सद्यः न दत्तं, तद् अग्रे चर्चे। नाम तदेव मातुः स्वसा पितुः स्वसा इति यद् कथयन् अस्ति तत् षत्वाभावे रूपम् इति कथयति। परन्तु मातुः स्वसा पितुः स्वसा इत्यत्र सत्यं नाम षत्वाभावे, नाम षत्वं कदा? समासे एव इत्यपि चिन्तयन्तु। समासः यदि न भवति तर्हि षत्वं न, तर्हि तु प्रयोगः पृथक् पृथक् एव वक्तव्यः। नाम असमस्तः प्रयोगः वक्तव्यः। मातुः स्वसा इति समासः नास्ति तत्र, पितुः स्वसा इत्येव। समीचीनम्। अग्रे कथयति, मूले किं कथयति? पितुः स्वसा इत्यत्रापि विशेषः नास्ति। यथा मातुश्वसा इति साधितं तद्वत् मातुः स्वसा पितुः स्वसा। परन्तु मूले पश्यन्तु। मूले तत्र नाम अस्मिन् पाठे यं पाठम् अहम् अत्र पश्यन् अस्मि तत्र मातुः स्वसा इति यद् लिखितं वर्तते तत्र संहितापूर्वकं लिखितं वर्तते। नाम यथा मातुः श्वसा इत्यत्र संहिता वर्तते, नाम मातुः श्वसा इत्यनयोः सामीप्यम् अस्ति, तद्वत् मातुः स्वसा इत्यत्रापि सामीप्यमेव कृतं वर्तते। वस्तुतः मातुः स्वसा इत्यत्र समासः नास्ति इत्येव अवगच्छन्तु। एवं किल? न वा? कुतः? यतः समासे एव षत्वम् उक्तम्, अतः तत्र किञ्चित् मध्ये स्पेस् दातव्यं। मातुः स्वसा एवं वक्तव्यम्। एवमेव पितुः स्वसा इत्यत्रापि। अत एव व्याख्यायां सम्यक् लिखितवान्। पश्यन्तु अधः। न भवतां पाठः कथं स्यात् पुस्तकेषु तत् अहं न जानामि। मम पुस्तके एवं पाठः, नाम संहितायुक्तः पाठः दृश्यमानः वर्तते। अथवा संहितां विधाय एव इदं लिखितं स्यात्, समासविवक्षा तत्र न स्यात् इत्यपि भवितुमर्हति मूले। परन्तु स्पेस् दत्वा यदि लिखेम तर्हि स्पष्टता भवति, क्लेशो न भवति। यथा व्याख्यात्रा लिखितं मातुः स्वसा पितुः स्वसा इति अलुकि षत्वाभावे रूपम्। नाम परन्तु अलुकि इति कथयन् अस्ति खलु। अलुक् परन्तु व्याख्यात्रा उच्यते स्वसा इति अलुकि षत्वाभावे रूपम्। अलुक् तत्र विकल्पेन उच्यते।
ऋदन्तात् षष्ठ्याः अलुग् वा स्यात् स्वसृपत्योः परयोः। अलुक् विकल्पेन उच्यते, परन्तु यत्र अलुक् वर्तते नाम षष्ठ्यन्तता यत्र श्रूयमाणा वर्तते मातुः पितुः च शब्दस्य, तत्र समासे गम्यमाने एव अलुक् नाम समासे एव अलुकः प्रसङ्गः किल, तत्र षत्वं भवति, विकल्पेन भवति। षत्वं वा स्यात् विकल्पेन इति। तर्हि विकल्पेन षत्वम् उक्तं यदि समासे, तर्हि समासे षत्वाभावः अपि भवितुम् अर्हत्येव किल, नास्ति क्लेशः। सत्यं सत्यम्। अतः सर्वमपि सम्यक् अस्ति, मूले सम्यगेव उक्तमस्ति। मातुः स्वसा पितुः स्वसा इति समासे विकल्पेन षत्वं समीचीनम्। अतः व्याख्यात्र उक्तं मातुः स्वसा पितुः स्वसा इति अलुकि षत्वाभावे रूपं, नाम अलुकि सति षत्वाभावे इदं रूपं भवति। सत्यं यद्मया उक्तं नाम समासे एव षत्वं भवति, समासः यदि नास्ति तर्हि षत्वं न भवति, तदपि सत्यं, तत्रापि क्लेशो नास्ति। परन्तु तत्र समासे अपि विकल्पेन षत्वविधानम् अस्ति। अतः नाम समासप्रयोगः मातुः श्वसा इति यथा श्रूयते तद्वद् मातुः स्वसा इत्यपि अस्ति एव। अधुना निर्भ्रान्तिः। यथा पितृश्वसा इति प्रयोगः वर्तते तद्वद् पितुः स्वसा इत्यपि पितुः श्वसा इति प्रयोगः यथा दृश्यते तद्वद् पितुः स्वसा इत्यपि प्रयोगः भवत्येव, नास्ति क्लेशः, सर्वत्र समासः अस्ति अत्र। यदि तु भवन्तः समासमेव न कुर्वन्ति तर्हि तु षत्वप्रसङ्गः एव नास्ति, सर्वथा एव नास्ति। तर्हि तु पितुः स्वसा इति एकमेव रूपं वक्तव्यं, तावदेव। अतः व्याख्याता यद् अधः उक्तं किं मातुः स्वसा पितुः स्वसा इति अलुकि षत्वाभावे रूपं, तत् समस्तप्रयोगः एव, सः निरस्तप्रयोगः नास्ति, व्यस्तप्रयोगः नास्ति, समस्तप्रयोगः एव अस्ति। अतः तद् योजयन्तु अङ्कन्या तत्र उपरि, अथवा किञ्चित् तत्र करेक्षन् कर्तव्यम्, अथवा मध्ये डेश् वा स्थापयन्तु। मातुः स्वसा पितुः स्वसा इति अलुकि नाम अलुक् जातः वर्तते। अलुक् क्व भवति, समासे भवति खलु। पृथक् पदे सति तु अलुकः प्रसङ्गः एव न भवति, तत्र तु नाम तत्र लुकः आपत्तिरेव न भवति, अतः अलुक् कुतः तत्र। अतः मातुः स्वसा पितुः स्वसा इति षत्वाभावे समासे एव तद्रूपम् इति व्याख्यातुः अभिप्रायः। अस्तु, किञ्चित् व्याख्यातुः तत्र स्पेस् दृष्ट्वा भ्रान्तिः जाता आसीत्, अधुना स्पष्टं भवतामपि स्पष्टं स्यात् इति चिन्तयामि। अस्तु, तर्हि एतावता अस्माभिः तत्र अलुक् पक्षे विद्यमानानि रूपाणि एव दृष्टानि वर्तन्ते। अलुक् पक्षीयानि एव रूपाणि अस्माभिः दृष्टानि सन्ति। विभाषा स्वसृपत्योः इत्यनेन यः अलुक् विकल्पेन विधीयते। इदानीं लुक् पक्षे नाम विकल्पेन खलु अलुक् विहितः, तर्हि पक्षे लुक् भवति इति अर्थः खलु। लुक् पक्षे अस्ति कश्चन विशेषः, तदर्थं सूत्रं पठ्यते। किं मातृपितृभ्यां स्वसा इति सूत्रं पठ्यते। तत्र मातृपितृभ्याम् इति पञ्चमी विभक्तेः द्विवचनान्तं भवति, एवं किल। मातुः पितृभ्याम् अन्यतरस्याम् इत्यस्मात् सूत्रात् प्रागिदं सूत्रं पठितं। चतुरशीतितमं सूत्रं वर्तते। किमुच्यते? आभ्यां परस्य स्वसुः सस्य शः स्यात् समासे। लुक् पक्षे एषः नियमः विशिष्टः उच्यमानः वर्तते। मातृपितृभ्यां स्वसा नाम मातृशब्दात् पितृशब्दात् च षत्वविधायकमेव इदमपि सूत्रं। स्वसुः सस्य शः स्यात् नाम स्वसु सकारः यः वर्तते तस्य स्थाने षकारः भवति समासे, एवं किल। स्वसुरिति कथयति अग्रे सूत्रे षष्ठ्यर्थे प्रथमा, तत् पूर्वमेव उक्तम् अस्माभिः, नाम मातृपितृभ्यां स्वसा इत्यस्मादेव खलु स्वसा इति प्रथमान्तस्य पदस्य अनुवर्तनं मातुः पितृभ्याम् अन्यतरस्याम् इत्यत्र इत्यत्र अस्माभिः दृष्टम्।
अत्र विपरीतम् अस्ति। अष्टाध्याय्यां मातृपितृभ्यां स्वसा इति सूत्रं पूर्वं वर्तते, मातुः पितृभ्याम् अन्यतरस्याम् इति सूत्रम् अनन्तरं वर्तते। तत्र मातृपितृभ्यां स्वसा इत्यतः स्वसा इति पदं मातुः पितृभ्याम् इत्यत्र अनुवर्तते। तत्र स्वसा इत्यत्र षष्ठ्यर्थे प्रथमा अस्ति इति अस्माभिः पूर्वं दृष्टमेव, चर्चितमेव। तदेव अत्र कथयन्नस्ति, नाम षष्ठ्यर्थे प्रथमा वर्तते, तच्च व्यत्ययेन, नाम स्वसृशब्दस्य इति अर्थः लभ्यते इत्यर्थः। समीचीनम्। अपि च इदमपि चिन्तयन्तु, एतद् विभाषा स्वसृपत्योः एतेन सह अपि सम्बद्धं वर्तते अयं विचारः अथवा इदं सूत्रं। कुतः? विभाषा स्वसृपत्योः इत्यनेन विकल्पेन तत्र अलुक् विहितः वर्तते, अतः लुक् पक्षे अस्माभिः चिन्तनं क्रियमाणं वर्तते। तर्हि पितुः मातुः स्वसा इति लौकिकविग्रहः, मातृ स्वसृसु इति अलौकिकविग्रहः, षष्ठीसमासः, प्रातिपदिकसंज्ञा सुब्लुक् भवति अत्र, यतः विकल्पेन अलुक् आरब्धः वर्तते। का स्थितिः आयाता? मातृस्वसृ इति स्थितिः आयाता। अतः तत्र मातृपितृभ्यां स्वसा इत्यनेन स्वसुः सस्य शः स्यात् समासे, नित्यमेव भवति, तत्र विकल्पः नास्ति। पूर्वं तु विकल्पः आसीत् मातुः पितृभ्याम् अन्यतरस्याम् इत्यनेन। अतः मातृश्वसृ इत्येव तत्र लभ्यते। मातृश्वसृ इत्यत्र विभक्तिकार्यं कृत्वा प्रथमाविभक्तेः एकवचने मातृश्वसा इत्येव प्रयोगः व्यवहर्तव्यः, यदि लुक् न कर्तव्यः ततः। तर्हि एवमेव पितृश्वसा नास्ति उदाहरणविशेषः। पितुः स्वसा पितृश्वसा इत्येव कथयति अग्रे। लुक्पक्षे नित्यमेव षत्वम् इति। आदेशप्रत्ययसकारत्वाभावात् अप्राप्ते षत्वविधिरयं, नाम आदेशप्रत्ययोः इत्यस्य प्राप्तिः नासीत्। कुतः? अत्र स्वसृशब्दे यः सकारः वर्तते सः सकारः न तु आदेशभूतः, नाम कश्चन पूर्वं यथा धात्वादेशः स इत्यादीनां प्रवृत्तौ किं पश्यामः वयं, षकारः भवति आदौ, तस्य स्थाने सवर्णः आगच्छति। तथा तु अत्र न जातं वर्तते। अत्र तु स्वाभाव्येनैव सवर्णः वर्तते। अपि च प्रत्ययसकारत्वाभावात् कस्यचित् प्रत्ययस्यापि अवयवभूतः एषः सकारः नास्ति। अतः आदेशप्रत्ययोः इत्यस्य प्राप्तिर्नास्ति। अतः कथयति आदेशप्रत्ययसकारत्वाभावात् अप्राप्ते षत्वविधिरयम्, नाम तद् अप्राप्ते सति अयं विधिः षत्वस्य आरभ्यते इति। कः? मातुः पितृभ्याम् अन्यतरस्याम् इति वा, अपि च मातृपितृभ्यां स्वसा इति वा, एवं किल। अग्रे कथयति षत्वविधौ समासग्रहणानुवृत्तेः फलं दर्शयति, असमासे त्विति। प्रत्युदाहरणमर्थात् असमासेतु इति, नाम षत्वविधौ इत्यत्र समासेऽङ्गुले सङ्गः इत्यस्मात् सूत्रात् समासे इत्यस्य अनुवर्तनम् आसीत् किल। अतः समासे एव षत्वविकल्पः वा अथवा नित्यतया षत्वम् इदं। षत्वविकल्पः मातुः पितृभ्याम् अन्यतरस्यां, नित्यषत्वं मातृपितृभ्यां स्वसा इति, एवं किल। यत्र तावत् समासो नास्ति तत्र तु षत्वस्य प्रसङ्गः एव नास्ति। नाम वाक्ये वैकल्पिकं षत्वं नास्ति इत्यर्थः, वाक्यविकल्पेन षत्वं न भवति इत्यर्थः। वाक्यं किं? पितुः स्वसा इति वाक्यं, मातुः स्वसा इति वाक्यम्। एषा मम पितुः स्वसा वर्तते, एषा मम मातुः स्वसा वर्तते, तत्र नास्ति षत्वेन सम्बन्धः, सकारः एव प्रयोक्तव्यः। षष्ठ्याः लुक्पक्षे तु नित्यं षत्वं मातृश्वसा पितृश्वसा इति, षष्ठ्याः अलुकः पक्षे तु विकल्पेन षत्वं मातुश्वसा मातुस्वसा पितुश्वसा पितुस्वसा, एवं रीत्या अवगन्तव्यम्। अत्र मूले मातुस्वसा पितुस्वसा इति संहितां कृत्वा लिखितवान् अस्ति सः सम्पादकः अथवा व्याख्याता अथवा ग्रन्थकारः। यद्यपि अत्र युक्तियुक्तं तु इदमेव स्यात्, किञ्चित् स्पेस् दद्यात् मध्ये, सः मातुः एतदनन्तरं स्पेस् दद्यात्, ततः अग्रे किञ्चित् गत्वा स्वसा इति लिखेत्।
एवं पितुः एतदनन्तरं स्पेस् दद्यात्, नाम असंहितां कुर्यात्। स्पेस् अर्थात् असंहिता। ततः स्पष्टतया ज्ञायते यत् अत्र वाक्यम् अस्ति, समासः नास्ति। ग्रन्थान्तरेषु अथवा टीकान्तरेषु तथा स्पेस् दृश्यमानं वर्तते, अतः तैः सम्यगेव कृतम् इति एतावान् विचारः मातृपितृभ्यां स्वसा इति सूत्रस्थः। एवञ्च इति अलुक्समासप्रकरणम् अस्माभिः एकादशभिः पाठैः तत्र अलुकसमासप्रकरणस्य चिन्तनम् अत्र विहितं। विशिष्टाः विचाराः अत्र अलुग्विषयकाः दृष्टाः। तत्र मन्ये एते विचाराः बहुभिः अवगताः स्युः। तेषाञ्च भवन्तः शास्त्रपठनवेलायां, पाठनवेलायां, संस्कृतसाहित्यपठनवेलायां नूनमेव लाभं प्राप्स्यन्ति इति अहं भावयामि, विश्वसिमि च। इति श्रीवासुदेवदीक्षितविदुषा विरचितायां सिद्धान्तकौमुदीव्याख्यायां बालमनोरमायाम् अलुक्समासप्रकरणं समाप्तम्। एवञ्च अत्रैव इदं प्रकरणं समाप्तं भवति। अग्रिमे पाठे वयम् अग्रिमं प्रकरणम् आदाय उपस्थिताः भवामः। तच्च प्रकरणं चरमं प्रकरणम् अस्य समासप्रपञ्चस्य भवति। समासाश्रयविधिप्रकरणं। चरमं नाम अन्तिमम्। अतः तत् किञ्चित् प्रकरणं दीर्घं वर्तते, नाम एतत् अलुक् इत्यादि अपेक्षया किञ्चित् दीर्घं वर्तते, परन्तु शास्त्रव्यसनिनां, शास्त्रासक्तानां च भवतां दीर्घप्रकरणं लघुप्रकरणं किमपि नास्ति। अस्माकं तु स्वाध्यायः तत्र आमरणव्याधिः भवति। नाम जीवनस्य अन्तिमं दिनं यावदपि अस्माभिः स्वाध्यायः कर्तव्यः इति सङ्कल्पं पुरस्कृत्य ऋषीणां विद्यानाम् आसां संरक्षणे अस्माभिः प्रवृत्तैर्भाव्यम् इति अलमतिविस्तरेण इहैव मङ्गलं क्रियते। एवञ्च एकादशः पाठः अत्र समाप्तिं गच्छति। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।